श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्री भगवान् उवाच त्रिविधा भवति श्रद्धा तेनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धा मयोऽयं पुरुषो यो यच्छ्रद्धः स एव स। यजन्ते सात्विका देवान्यक्षरक्षांसि राजसा प्रेतान् भूतगणाश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते तपोजनाः दम्भाहंकार संयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आरसतोऽपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्य तपस्य तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्याः स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रिया कट्वं लवणातुष्ण तीक्ष्णरुक्षविदायिनः आहाराः रजसश्रेष्ठा दुःखशोकमयप्रदा यातयामं गतरसं पूतिः पर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अपराकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स्वसात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विधिराजसम्। विधिनमशिष्टान्न मन्त्रहीनमदक्षिणम् श्रद्धा विरहितं यज्ञं तामसं परिचक्ष्यते। देवद्विज गुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तपोच्यते। अनुद्वेग कर्म वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तपोच्यते। मनः प्रसाद सौम्यत्वं मौनमात्रं विनिग्रहः भावसंशुद्धिरिते तपो मानसमुच्यते। श्रद्धया पर्याप्तं तपस्त्वा त्रिविधं नरैः अबलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्ष्यते। सत्कारमानपूजार्थ तपोदम्भेन चैव यद् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। मूढग्रहणात् मनुयात् पीडया क्रियते तपः परस्योत् साधनार्थं वा तत्तामसमुदाहृतं। दातव्यमिति यद्दानं दीयतेनुपकारिणे देशकाले च पात्रे च तद्दानं सात्विकं स्मृतं। हेतुपत्युपकारार्थं फलमुद्देश्य वा पुनः दीयते च परिक्लेशं तद्दानं राजसं स्मृतम्। अदेशकाले यद्दानं पात्रेभ्यः च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सदिति निर्देशो ब्रह्मस्त्रिविधः स्मृतः ब्रह्मणाश्च तेन वेदाश्च यज्ञाश्च विहिता पुरा। तस्मादुम्मित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम्। तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। सद्भावे साधुभावे च सदिते तत् प्रयुज्यते प्रशस्ते कर्मणि तथा सत्शब्दः पार्थयुज्यते। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येव विधीयते। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यद् असदित्युच्यते पार्थ न च तत्प्रेत्य नो ह्यः। ओम तत्सदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः। तमेव माता स पिता तमेव तमेव बन्धुश्च सखा तमेव विद्या द्रविणं तमेव सर्वं मम देव देव।
सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम नमः।